ॐ श्रीवाराह्यै नमः। वाराही अनुग्रहाष्टकम्। ईश्वर उवाच मातर्जगद्रचननाटकसूत्रधारस्त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयता दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसुकलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस्त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयता दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसुकलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस्त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक्
कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयता दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसु कलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस् त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयता दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसु कलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस् त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते
त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयता दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसु कलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस् त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयता दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसु कलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस् त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयता दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे
चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसुकलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस्त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयताद्दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसुकलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस्त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयताद्दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसुकलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य
त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः। त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु। किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां। मातर्जगद्रचननाटकसूत्रधारस् त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु। नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते। त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयताद्दयालो। इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं। भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसुकलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः। त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु। किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां। मातर्जगद्रचननाटकसूत्रधारस् त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु। नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते। त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयताद्दयालो। इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं। भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसुकलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः।
त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस् त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयताद्दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतोमतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसुकलोल्लसितावतंसा त्वं देवि वामतनुभागहरा हरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस् त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयताद्दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतोमतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसुकलोल्लसितावतंसा त्वं देवि वामतनुभागहरा हरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां
किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस् त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयताद्दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतोमतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसुकलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस् त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयताद्दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतोमतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसुकलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस् त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु
नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयता दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसु कलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस्त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयता दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिसु कलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस्त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः
मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयता दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिषु कलोल्लसितावतंसा त्वं देवि वामतनुभागहरा हरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस्त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयता दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिषु कलोल्लसितावतंसा त्वं देवि वामतनुभागहरा हरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस्त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयता दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे
लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिषु कलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र श्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस् त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयता दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिषु कलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र श्रियः पटुगिरः कियदेवमस्तु किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानवदर्चितायां किं दुष्करं त्वयि सुकृतस्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां मातर्जगद्रचननाटकसूत्रधारस् त्वद्रूपमाकलयितुं परमार्थतोऽयम् एषोऽप्यनीश्वरपदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावकमादधातु नामानि किन्तु गुणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बितभवाम्बुनिधिर्यतो यत् त्वन्नाम संसृतिरियं ननु नः स्तुतिस्ते त्वच्चिन्तनादरसमुल्लसदप्रमेयानन्दोदया समुदितः स्फुटरामहर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेऽर्थमिति पूरयता दयालो इन्द्रेन्दुमौलिविजिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बता त्वं भूया भवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराहमूर्ते वाराहमूर्तिरखिलार्थकरित्वमेव प्रालेयरश्मिषु कलोल्लसितावतंसा त्वं देवि वामतनुभागहराहरस्य त्वामम्ब तप्तकनकोज्ज्वलकान्तिमन्तर् ये चिन्तयन्ति युवती तनुमागलान्तां
चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्रां तेषां पदाम्बुजयुगं प्रणमन्ति देवाः। त्वत्सेवनस्खलितपापचयस्य मातर्मोक्षोऽपि यत्र न सतां गणनामुपैति। देवासुरोरगनृपालनमस्य पादस्तत्र स्त्रियः पटुगिरः कियदेवमस्तु। किं दुष्करं त्वयि मनोविषयं गतायां, किं दुर्लभं त्वयि विधानवदर्चितायां। किं दुष्करं त्वयि सुकृतस्मृतिमागतायां, किं दुर्जयं त्वयि कृतस्तुतिवादपुंसां। श्रीवाराही अष्टकं सम्पूर्णम्।